पुरुषाय नमः। हरि ओम अभेदोदन्तु वनयो पुंहादेव वीयवः असिगलोकः सुदेवदः द्युद्युभिरहोभिरक्तोभिर्भियक्तञ्जवोदधात्ववसानां समये सविता ते शरीरेभ्यः पृथिव्यां लोकमिच्छतो तस्मै तुतियन्तां श्रीयाः वायोः पुनातु सविता पुनात्वग्निर्भ्रातसासुर्तसिकप्रत्ससा विरुतियन्तां श्रियाः असपत्येव निगदनं पर्णेव वसतिकृता गोभाद इत्किला सतदसनवथवुरुहं सविता ते शरीराणि मातुरुपस्थाववदो तस्मै पृथिवी सम्भव हृदापदौ त्वा देवतागामुपोदगे लोके निदधां यशो अवनः शोषुजातहं परं प्रतिगो अनुवरेहि पन्थाञ्जस्ते अन्यइलरो देवयानात चक्षुषमादे शृण्वदे ते ब्रवीविमानः प्रदग्निरिहो मोदवीरन्द संवादः सङ्हिते घृणिः शन्ते भवन्त्विष्टकाः शन्ते भवन्तु अग्नयः पार्थिवा श्रोमात्वा विशोऽसुरन्न कल्पन्तान्ते दिशस्तुभ्यमापः शिवतमास्तुभ्यं भवन्तु सिन्धवः अन्तरिक्षं शिवन्तुभ्यं कल्पन्तान्ते दिशः स्वाः असमन्वदेरीगते सक्रावध्वोत्तिष्ठाप्रदरदासखागः अत्रादहिवो शिवदे असञ्जीवन् भगवत्तरे मा विवदन् अपागमोपकृतिः पथोरवः अपामार्गतपस्मदपदुः शुभ सुमित्रियान आपदोकधयः सन्तु दुर्मित्रियास्तस्मै सन्तु दोस्मान् द्वेष्टिदन्तत्वयं दिखवः अनटवाहमन्वारभामहे सौरभे यज्ञसुपस्तगे स न इन्द्र इव देवेभ्यो बुद्धिः शन्तारणो भव उद्भयन्तमसस्पर्श्वः वसिघन्त उत्तरं देवं देवत्राशोर्जमगन्मतियोतिर्तवम् इवं जीवेभ्यः परिधिं दधामि वैकान्नुगादवरो अर्थमेदं शतं जीवन्तु शरदः पुरुचिरन्तं मृत्युं दधातां प्रभवेन अगनायोग्जीववसुभोर्जविखञ्जरः आरेवादस्वर्चुरम् आयुक्मानगने हविकाप्रेधानो घृतप्रतीको घृतगो निरेधि घृतं पीत्वा मधुसारोगजं पीदेव पुत्रमभिरक्षदादिमान् स्वाहा परिमेघावने गतवर्चकने मह्रेकत देवेकवक्रश्रवः इवान् आददह्रेकदे कृपयादग्निं प्रहीणो मिदुरञ्जमराजिकं गच्छतोरिप्रवाहः इहैवायमितरोदातवेदादेवेभ्यो हविकं वहप्रदानन्न वहपवञ्जातवेदः पितृभ्यो तत्रैनान् वेत्थनिहितान् पराके मेदसः कुल्या उवदान् श्रवन्तो सतया एकामाशिकः सन्नवन्ताक्सुवाः श्योना पृथिवीनो भवान्तरक्षराणि वेसने दच्छानः शर्मपरथाः अपनः शोषुजरगम्ब अस्मात्त्वमधिजातोऽसितुपदयञ्जागतां पुनः असौ स्वर्गाय लोकाय सदाः हरिः ॐ ऋतं वाचं प्रपदिगे मनोदधो प्रपदिगे साम